श्री बृहस्पति उवाच नमो हराय देवाय महामाया त्रिशूलिने तापसाय महेशाय तत्त्वज्ञानप्रदायिने नमो मौञ्जाय शुद्धाय नमः कारुण्यमूर्तये नमो देवादिदेवाय नमो वेदान्तदायिने नमः पराय रुद्राय सुपाराय नमः विश्वमूर्ते महेशाय विश्वाधाराय ते नमः मलात्मने कालकालाय कालाय कालातीताय काला ते नमः जितेन्द्रियाय नित्याय चितक्रोधाय ते नमः नमः पाषाण्डभङ्गाय नमः पापहराय ते नमः पर्वतराजेन्द्रकन्यकापतये नमः योगानन्दाय योगाय योगिनां पतये नमः प्राणायामपरायणं तु प्राणरक्षाय ते नमः मूलाधारे प्रविष्ठाय मूलदीपात्मने नमः नाभिकन्दे प्रविष्टाय नमो हृद्देशवर्तिने सच्चिदानन्दपूर्णाय नमः परात्मने नमः शिवायद्भूतविक्रमाय ते नमः शिवायद्भूतविग्रहाय ते नमः शिवायाखिलनायकाय ते नमः शिवायामृतहेतवे नमः सूत उवाच इदं पठते नित्यं स्तोत्रं भक्त्या सुसंयुतः तस्य मुक्तिकरस्थास्याच्यं करप्रियकारणात् विद्यार्थी लभते विद्यां विवाहार्दी गृही भवेत् वैराग्यकामो लभते वैराग्यं भवतारकम् तस्माद्दिने दिने यूयामिदं स्तोत्रं समाहिताः पठन्तु भवना सार्धमिदम्बो भवनाशनम् इति श्रीस्कान्धमहापुराणे सूतसंहितायां बृहस्पतिकृतशिवनवरत्नस्तवः